ଜୟ ଜଗନ୍ନାଥ, ଜୟ ଜଗନ୍ନାଥ। ଜୟ ଜଗନ୍ନାଥ। हरि हरि बोला, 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 हरि हरि। हरि बोल, हरि बोल, हरि हरि बोल, हरि हरि बोल, हरि हरि बोल। व्यसेमहिदेवहितं ददायुः सदमिन्नो सरदो अन्ति देवा दशरानस्तकराजसं तनूनाम् पुत्रासो यत्र पितरो भवन्ति मानो मदीयारीकतर्जुगन्तो सर्वक्षं शान्ति शान्तिर्वशान्तिः साम शान्तिरेधि यतो यथा समीहसे तद्वानस्य महिमातो ज्ञायांश पूरुषः पादोऽस्य विश्वः भूतानि त्रिपादस्यामृतान् दिवि त्रिपादोऽर्धोदैतपुरुषः पादोऽस्येह भवत् पुनः ततो विष्णवक्रं कामस्थानसमे अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यरित्यत्पश्चाद् भूमि मथो पुरः तस्मात् जना सर्वहुतरितः सामानि जगनीरे छन्दागुंसे जगनीरे तस्माद्यजु तस्मादजायत तस्मादस्वाजायन्त एकेचो भयागतः गावो जगनीरे तस्मान् तस्मात् जाता अजावयः तं जग्मे बर्हि क्षितिरोच्यं पुरुषं जातामग्रतः तेन देवा अयजन्त साध्या यखायस्यै यत्पुरुष मुखमासि बाहुराजन्यः कल्पयन् यत्पुरुषेण हविका देव जज्ञ मतन्नुता वसन्तोषासि यज्ञेन जज्ञामयजन्त देव तानि धर्माणि प्रथमानि देहानाकमहिमानाः ततन्द्राजत।